श्रीमते रामानुजाय नमः। अथ तृतीयोऽध्यायः। श्रीशुक उवाच अथ सर्वगुणोपेतः कालः परमशोभनः यर्हेवाजञ्जन्मर्क्षं शान्तर्क्षग्रहतारकं दिशप्रसेदुर्गगनं निर्मलोडुगणोदयं महीमङ्गलभूयिष्ठ पुरग्रां व्रजाकरा नद्यप्रसन्नसलिला हृदा जलरुहश्रियः द्विजालिकुलसन्नादस्तबका वनराजयः ववौ वायुसुखस्पर्श पुण्यगन्धपः शुचिः अग्नेयश्च द्विजातीनां शान्तास्तत्र समिन्धत मनांस्यासन् प्रसन्नानि साधूनामसुरद्रुहां जायमाने जने तस्मिन् नेतुदुन्दुभयोः समं दिवि जगुक्किन्नरो गन्धर्वास्तुष्टो सिद्धचारणाः विद्याधर्यश्च अप्सरोऽपि समं तदा मुमुचुर्मणयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधरा जगुर्जुर् अनुसागरं निशीते तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद् यथा प्राच्यां दिशि इन्दुरिव पुष्कलः तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगं महार्हवैदूर्यकिरीटकुण्डल त्विषा परिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्चङ्गदकङ्कणादिभिः विरोचमानं वसुदेव ऐक्षत स विस्मयोत्फुल्लविलोचनो हरिं सुतं विलोक्यानतदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमो स्पृशन् मुदा द्विजेभ्यो युतमाप्लुतो गवाम् अथैनम् अस्तौत अवधार्य पूरुषं परं नताङ्गः कृतधीः कृताञ्जलिः स्वरोचिषा भारतसूतिकागृहं विरोचयन्तं गतभिः प्रभाववित् वसुदेव उवाच विदितोऽसि भवान् साक्षात् पुरुषप्रकृतेः परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदं सृष्ट्वाग्रे त्रिगुणात्मकं तदनु त्वं ह्यप्रविष्टः प्रविष्टैव भाव्यसे यथेमे विकृता भावास्तथा ते विकृतैः सह नानावीर्या पृथग्भूता विराजं जनयन्ति हि सन्निपत्य समुत्पाद्य दृश्यन्तेऽनुगता इव प्रागेव विद्यमानत्वान् न तेषामिह सम्भवः एवं भवान् बुद्ध्यनुमेयलक्षणैः ग्राह्यैर्गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वात् बहिरन्तरं न ते सर्वस्य सर्वात्मन आत्मवस्तुनः य आत्मनो दृश्यगुणेषु सन्निति व्यवस्यते स्वव्यतिरेकतो बुधः विनानुवादं न च तन्मनीषितं सम्यग्यतस्त्यक्त उपादतत् पुमान् त्वत्तोऽस्य जन्मस्थितिसंयमान् विभो वदन्त्यनीहाद् अगुणाद् विक्रियात् त्वयीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वाद् उपचर्यते गुणैः सत्वं त्रिलोकस्थितये स्वमाया विवर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनाते त्वमस्य लोकस्य भोरिरक्षिषुः गृहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोटियूतपैः निर्व्यूह्यमाना निहनिष्यसे चमूः अयं त्वसभ्यस्तव जन्मनौ गृहे श्रुत्वा अग्रजांस्ते न्यवधीत् सुरेश्वर सतेऽवतारं पुरुषैः समर्पितं श्रुत्वाधुनैवाभिसरत्युदायुधः श्रीशुक उवाच अथैनमात्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावत् कंसाद्भीता शुचिस्मिता देवक्युवाच रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षात् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयां तं त्वेषानं क्षेमदाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं न्याद्यगच्छत् त्वत्पादाभ्यं प्राप्य दृक्षयाद्य स्वस्थश्चेते मृत्युरस्मादपैति स्वत्तं घोरात् उग्रसेनात्मजान् त्राहि त्रस्तान् भृत्यवित्रासहासि रूपं चेदं पौरुषं ध्यानदिष्ण्यं मा प्रत्यक्षं मां सदृशां प्रशिष्टाः जन्मते मय्यसौ पापो मा विद्यान् मधुसूदन समुद्वजे भवद्धेतोः कंसादहमधीरधीः
उपसंहर विश्वात्मन् अधो रूपमलौकिकं शङ्खचक्रगदा पद्म श्रियाजुष्टं चतुर्भुजं विश्वं यदेतत् स्वतनौ निशान्ते यथावकाशं पुरुषपरो भवान् बिभर्ति सोऽयं मम गर्भगो भूत् अहो निलोकस्य विडम्बनं हि तत् श्रीभगवानुवाच त्वमेव पूर्वसर्गे भू प्रश्निस्वायम्भुवे सति तदायं सुतपा नाम प्रजापतिरकल्मषः युवां वै ब्रह्मणादिष्टौ प्रजासर्गे यदा ततः संयम्येन्द्रियग्रामं ते पाथे परमं तपः वर्षपाता तपहिमघर्म कालगुणाननु सह मानव श्वासरोध विनिर्धूत मनोमलौ शीर्णपर्णानिलाहार पनलाहारा उपशान्तेन चेतसा मत्तः कामानभीप्सन्तौ मदाराधनम् ईहतुः एवं वां तपितोस्तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनोः तदा वां परितुष्टोऽहम् अमुना वपुषा नघे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः प्रादुरासं वरदराट् युवयोः कामदित्सया व्रियताम्बर इत्युक्ते मादृशो वामृतः सुतः आजुष्टग्राम्य विषयावनपत्यौ च दम्पती न वव्राते पवर्गं मे मोहितौ मम मायया गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोगान् अभुञ्जातां युवां प्राप्य मनोरथौ अदृष्ट्वान्यतमं लोके शीलौदार्यगुणैः समम् अहं सुतो वामभवं प्रश्निघर्म इति श्रुतः तयोर्वां पुनरेवाहम् आदित्यामास कश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयेऽस्मिन् भवेऽहं वै तेनैव वपुषाथ वां जातो भूयस्तयोरेव सत्यं मे व्याहृतं सति एतद्वां दर्शितं रूपं प्राग्जन्मस्मरणाय मे नान्यथा मद्भवं ज्ञानं मर्त्यलिङ्गेन जायते युवां मां पुत्रभावेन ब्रह्मभावेन चासकृत् चिन्तयन्तौ कृतस्नेहौ यास्येते मद्गतिं परां श्रीशुक उवाच इत्युक्त्वा हरिस्तूष्णीं भगवानात्ममाया पित्तो सम्पश्यतो सद्यो बभूव प्राकृतः शिशुः ततश्च शौरिर्भगवत्प्रचोदितः सुतं समादायत् स सूतिकाग्रहात् यदा बहिर्गन्तुम् ईश तर्ह्यजा यो योगमाया जनिनन्दजायया तया हृदप्रत्यय सर्ववृत्तिषु द्वास्तेषु पौरेष्वपि शायितेष्वथ द्वारस्सु सर्वापिहिता दुरत्यया बृहत्कपाटाय सकील शृङ्खलैः ता कृष्णबाहे वसुदेव आगते स्वयं व्यवर्यन्त यथा तमोरवेः वर्षपर्जन्य उपांशु गर्जितः शेषोन्वगात् वारि निवारयन् फनैः मेघोन्मघोनि वर्षत्य सकृत् यमानुजा गम्भीरतो यौघ जवोमि फेनिला भयानकावर्त शताकुला नदी मार्गं ददौ सिन्धुरिव श्रियपतेः नन्दव्रजं शौर्यरूपेत्य तत्र तान् गोपान् प्रसुप्तान् उपलभ्य निद्रया सुतं यशोदा शयने निधाय तत् सुताम् उपादाय पुनर्गृहानगात् देवक्या शयनेन्यस्य वसुदेवोऽथ दारिकां प्रतिमुच्य पदोर्लोहम् आस्ते पूर्ववदावृतः यशोदानन्दपत्नी च जातं परमबुध्यत न तल्लिङ्गं परिश्रान्ता निद्रयापगतस्मृतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे तृतीयोऽध्यायः।